अथ अगस्त्याष्टकम्। अद्य मे सफलं जन्म चाद्य मे सफलं तपः। अद्य मे सफलं ज्ञानं शम्भो त्वत्पाददर्शनात्। कृतार्थोऽहं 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 महेश्वर। अद्य ते पादपद्मस्य दर्शनात् भक्तवत्सला। शिवः शम्भुः शिवः शम्भुः शिवः शम्भुः शिवः शिवः इति व्याहरतो नित्यं दिनान्यायान्तु यान्तु मे। शिवे भक्तिः शिवे भक्तिः शिवे भक्तिर्भवे भवे। सदा भूयात् सदा भूयात् सदा भूयात् सुनिश्चला। अजन्ममरणं यस्य महादेवान्यदैवतं। मा जनिष्यत मद्वंशे जातो वाद्राग्विपद्यताम्। जातस्य जायमानस्य गर्भस्थस्यापि देहिनः। मा भून्मम कुले जन्म यस्य शम्भुर्न दैवतं। वयं धन्या वयं धन्या वयं धन्या जगत्त्रये। आदिदेवो महादेवो यदस्मत्कुलदैवतम्। हरशम्भो महादेव विश्वेशामरवल्लभा। शिवशङ्कर सर्वात्मन्नीलकण्ठ नमोऽस्तु ते। अगस्त्याष्टकमेतत्तु यः पठेत् शिवसन्निधौ। अगस्त्याष्टकमेतत्तु यः पठेत् शिवसन्निधौ। शिवलोकमवाप्नोति शिवेन सह मोदते। इत्यगस्त्याष्टकम्। శివానుగ్రహ సిద్ధిరస్తు. శివానుగ్రహం ఛానల్ను లైక్, సబ్స్క్రైబ్ మరియు గంట బెల్ మ్రోగించి మీ అమూల్యమైనట్టి కామెంట్లను తెలిపి మరిన్ని వీడియోల కొరకు శివానుగ్రహం ఛానల్ను వీక్షిస్తూ ఉండండి. ఇట్లు మీ అట్లూరి మునిశేఖర్.